ॐ वक्रतुण्ड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। धातोः विहिताः प्रत्ययाः कतिविधाः सन्ति? पन् धातोः कृदन्त धातोः ये प्रत्ययाः विहिताः ते नामधातु कृदन्त and um, कृदन्त only. Three pratyay no कृदन्त only. धातोः विधीयमानाः प्रत्ययाः द्विधा भवति। त्रिंशत् प्रत्यय सार्वधातुकप्रत्ययः न न न सार्वधातुकप्रत्ययः आर्धातुकप्रत्ययः। धातोः विहिताः प्रत्ययाः द्विधा भवति। सार्वधातुकप्रत्ययः आर्धातुकप्रत्ययः। तत्र सार्वधातुक तिङ् सार्वधातुकप्रत्ययः अस्ति। कृत् सार्वधातुककृत् प्रत्ययाः सन्ति। तद्वत् आर्धातुकप्रत्ययाः सन्ति। अत्र अत्र एतत् स्मर्तव्यम्। अस्माभिः न दृष्टं तथापि सन् इति एकः प्रत्ययः अस्ति। श्रुतवान् किं सन् इति प्रत्ययः? सन् प्रत्ययः Desiderative. डेसिडरेटिव्। सन् इति प्रत्ययः अस्ति। कस्मिन् अर्थे प्रयुज्यते? डेसिडरेटिव्, इच्छार्थे। इच्छार्थे सन् प्रत्ययः भवति धातोः इति। इच्छार्थे सन्, इच्छार्थे सन् इति प्रसिद्धः। यथा मुमुक्षुः इति मुमुक्षा, मुमुक्षा इति क्रियापदम्। तेन मुमुक्षा इति आकारान्त प्रातिपदिकं। मुमुक्षुः इति कर्तरि अर्थे यस्य मुमुक्षा अस्ति सः मुमुक्षुः। मुमुक्षुः प्रत्ययः मुमुक्षुः, बुभुक्षुः, चिकीर्षुः, युयुत्सुः इत्यादि।
तत्र मुमुक्षु जिज्ञासु जिज्ञासु एते सर्वे कृदन्ताः एव धातोः एव कृदन्ताः सिद्ध्यन्ति कीदृशाः धातवः सनन्तधातवः सन्प्रत्ययान्तधातवः भवतु अस्मिन् विषये अनन्तरम् अन्यसन्दर्भे विस्तारेण पश्यामः किन्तु एतत् अत्र ज्ञातव्यं सन् इति एकः प्रत्ययः अस्ति इचार्थे सन् डेसिडरेटिव् अन्य सन् प्रत्ययः अपि अस्ति सन् इति अन्यः एकः प्रत्ययः अस्ति तदपि धातोः भवति उदाहरणार्थं यथा गुप् धातोः सन् प्रत्ययः तेन जुगुप्सते इति रूपं जुगुप्सते इति युक्ते किं डिस्पैस् हेट् इति अस्मिन् अर्थे सन् प्रत्ययः गुप् धातोः भवति किन्तु अत्र इच्छार्थः अस्ति वा डिसैर् टू हेट् नो तत्र सः अर्थः नास्ति सन् प्रत्ययः गुप् धातोः भवति तेन जुगुप्सते इति रूपम् अत्र पश्यतु सन् इति यदि ओके अत्र सन् तेन जुगुप्सते भवतु तद्वदेव पट् प्लस् सन् किं रूपं सन् न तु शन् सन् पीप टिष इति रूपं पठितुम् इच्छा पिपटिष अत्र पिपटिष इति धातुः तेन स्त्रीलिङ्गे टा प्रत्ययं योजयित्वा पठितुम् इच्छा पिपटिष इति आकारान्त रूपं सिद्ध्यति पिपटिष इति पिपटिष इति धातुः एषः अस्मिन् धातौ इच्छार्थः अस्ति इच्छार्थे सन् किन्तु अत्र न अत्र इच्छार्थे सन् धातोः न प्रयुज्यते अन्यः विषयः अपि अस्ति अत्र सन् प्रत्ययः वदतु आर्धधातुकप्रत्ययः वा सार्वधातुकप्रत्ययः आर्धधातुकप्रत्ययः आर्धधातुक यदि आर्धधातुकप्रत्ययः भवति वयं जानीमः किं बलादि आर्धधातुकप्रत्ययानाम् इडागमः भवति अत्र इटागमः अस्ति भवति किल किन्तु गुप् सेट् धातुः इति कृत्वा अत्र इट् न भवति किमर्थं न भवति अत्र सन् न तु आर्धधातुकप्रत्ययः धातोः परः एव भवति प्रत्ययः यद्यपि धातोः परः प्रत्ययः भवति तथापि न तु आर्धधातुकप्रत्ययः न तु सार्वधातुकप्रत्ययः न भवति एव कथं भवति तिङ्क्षित् सार्वधातुकं सन्तु न तु तिङ् न तु षित् कथं सार्वधातुकं भवति न भवति एव आर्धधातुक तदपि न अतः यत् मया पूर्वम् उक्तं धातोः परः ये प्रत्ययाः विधीयन्ते ते सार्वधातुक आर्धधातुकाः इति उक्तं किल तत् विभजनं तु एतत् सन् प्रत्ययं वर्जयित्वा एव अत्र सन् न तु आर्धधातुक प्रत्ययः न तु सार्वधातुक अपि इति एतावदपि विषयः एतावदपि सूत्रपाठे अस्ति कानिचित् विषयानि सन्ति सूत्रपाठे चिन्ता मास्तु अत्र अस्माकं कृते एतत् एव पर्याप्तं
धातोः परः ये प्रत्ययाः विहिताः सार्वधातुकप्रत्ययः अथवा आर्धधातुकप्रत्ययः। सूत्रपाठे अन्यः प्रत्ययः अपि दृश्यते, धातोः परः भवति, किन्तु सः प्रत्ययः न तु सार्वधातुकप्रत्ययः न तु आर्धधातुकप्रत्ययः अपि। एतत् ज्ञातव्यमेव। एतत् न तु अत्र आवश्यकं, किन्तु अस्माकं कृते एतावत् प्रत्ययाः अपि सन्ति इति ज्ञानार्थमेव उच्यते मया। चिन्ता मास्तु, अस्माकं कृते एतदेव अलं। धातोः ये प्रत्ययाः विधीयन्ते तेषां विभजनं द्विधा भवति। द्विजा कृतम् अस्ति, सार्वधातुकाः आर्धधातुकाः इति। एतत् विषये अन्य संदर्भे विस्तारेण पश्यामः। सन् प्रत्ययः कथं कति सन् प्रत्ययाः सन्ति। सन् प्रत्ययः एतेन ज्ञातुं शक्यते, द्विविधा भवति। एकः सन् न तु इच्छार्थे सन्, एकः सन् इच्छार्थे, अन्य सन् न तु इच्छार्थे। तत्तु विशेषार्थे सन् वक्तुं शक्यते, विशेषार्थे प्रयुज्यते। तस्मिन् विशेषार्थे सन् धातोः परः भवति, न तु सर्वेभ्यः धातुभ्यः केवलं त्रिभ्यः धातुभ्यः एव सन् प्रत्ययः तत्सन् विशेषार्थ सन् प्रत्ययः भवति। तेन विशेष अर्थः सिद्ध्यति। जुगुप्सा इत्युक्ते टु हेट, टु डिस्पैस्, तस्मिन् अर्थे एव जुगुप्सते। तद्वदेव तिज् धातोः, तेन तितिक्षा, तितिक्षा इति। तितिक्षा इत्युक्ते किं वदतु। इच्छार्थे सन् सहनं न, सर्वदुःखं सकलं सर्वदुःखानाम् अप्रतिकारपूर्वकं चिन्ताविलापरहितं सा तितिक्षा चिन्ताविलापरहितं इति कथ्यते। तत्तु विकथ्यते। वेदान्त वेदान्ते तितिक्षा इति अस्य अर्थः उक्तमस्ति। तत्र तत्तु तितिक्षा इति पदस्य कः अर्थः, कः अर्थः? सन्नर्थ इच्छार्थे सन् वा न? यथा मुमुक्षा, जुगुप्स, चिकीर्षा, पिपटिषा अस्ति, तद्वत् तितिक्षा। अत्र सन् अस्ति, किन्तु न तु इच्छार्थे। तितिक्षा इत्युक्ते टु विथ्स्टाण्ड्, टु फॉरबेर, टु एन्ड्योर्। तान् तितिक्षस्व भारत इति भगवता उक्तं गीतायाम्। अत्र विशेषार्थे सन् प्रत्ययः धातोः तिज् धातोः परः भवति। तिज्, यथा तिज्, यथा अत्र गुप् धातोः परः सन्, तद्वत् किद् धातोः, कित् इति धातोः परः विशेषार्थे सन् प्रत्ययः भवति। तेन चिकित्सा भवति। चिकित्सा इत्युक्ते किम्? ट्रीटमेंट। ट्रीट्मेंट। चिकित्सा इति तत्र इच्छार्थे अस्ति वा सन्? डिसैरिंग टू ट्रीट द पेशेंट न, तदर्थे न भवति। चिकित्सा तत्तु किद् इति धातोः परः सन् विशेषार्थे भवति। कस्मिन् अर्थे भवति? विशेषार्थे, व्याधि प्रतिकारे अर्थे सन् भवति। तत्र यथा निन्दार्थे अत्र गुप् धातोः सन्, अत्र क्षमार्थे, क्षमा इज एंड्योरेंस, क्षमार्थे तिज् धातोः सन् विशेषार्थे सन् भवति। तद्वत् अत्र व्याधि प्रतिकारार्थे किद् धातोः, एते विशेषार्थ सन् इति वक्तुं शक्यते। विशेषार्थे सन् इति
मया उच्यते विशेषार्थसन् इति कोऽपि सन् प्रत्ययः नास्ति। केवलं सन् इति एव प्रत्ययः उच्यते। मया उच्यते विशेषार्थे सन् इति। जिगुप्सा, जिगुप्सा, तितिक्षा, चिकित्सा, एते त्रयः न तु इच्छार्थे अस्ति, एतत् स्मर्तव्यम्। अतः न तु आदधातुक सन्, आदधातुक संज्ञा नास्ति सन् प्रत्ययस्य। अन्येभ्यः धातुभ्यः सन् प्रत्ययः भवति इच्छार्थे। पिपठेशा, जिज्ञासा, जिहासा। अवगम्यते वा? ओके, भवतु। अतः धातोः परः प्रत्ययः सार्वधातुकाः अधधातुकाः इति विभज्यते। तत्रापि कृत् प्रत्ययाः सन्ति। कृदन्तेन प्रातिपदिकं सिद्ध्यति। कृदन्ताः कृदन्ताः प्रातिपदिकं भवति। तदिति समासाश्च कृदन्ताः, समासान्ताः, तदितान्ताः। कृदन्ताः इत्युक्ते कृत् अन्ताः, कृदन्ताः इत्युक्ते कृत् प्रत्ययः सार्वधातुक कृत् प्रत्ययाः सन्ति। तत्रापि कृत्, कृत् इत्युक्ते यः प्रत्ययः धातु सूत्रपाठे एकं विषयमपि वदामि। स्मरन्तु। सूत्रपाठे धातोः इति एकम् अधिकारसूत्रम् अस्ति। तृतीय अध्याये प्रथमपदे अस्ति धातोः। धातोः इति तृतीय अध्यायस्य प्रथमपदस्य 91तम सूत्रम्। धातोः, धातोः इति पंचमी विभक्तिः। धातुशब्द, धातुः, धातवः किल। धातोः इति पंचमी इति एतत् सूत्रमस्ति, अधिकारसूत्रम्। अधिकारसूत्रम् इत्युक्ते टापिकल् सूत्र इत्युक्ते अधिकारः, दिस् स्पान्। यानि कार्याणि भवन्ति ते सर्वे, यानि ये प्रत्ययाः विधीयन्ते, those pratyas which are ordained, they come after the dhatu. तदेव अर्थः अस्य सूत्रस्य। अस्य सूत्रस्य अर्थः नास्ति। एतत् सूत्रम् अनुवृत्तिरूपेण आगच्छति अन्य सूत्रेषु, तत्र अर्थः भवति। धातोः इति अधिकार सूत्रे ये प्रत्ययाः सन्ति तिङ् भिन्नाः, ते सर्वे कृत् प्रत्ययाः इति। एतदपि सूत्रमेव। कृदतिङ्, ये प्रत्ययाः तिङ् भिन्नाः, ते सर्वे कृत् प्रत्ययाः। ते सर्वे कृत् प्रत्ययाः। अवगम्यते वा? ये प्रत्ययाः धातोः इति अधिकारे उच्यन्ते तिङ् भिन्नाः प्रत्ययाः, तेषां नाम एव कृत् इति। कृत् प्रत्ययाः ते धातोः परः भवति। धातोः परः भवति इति। एतावत् कृत् प्रत्ययाः के इति ज्ञातुं शक्यते। अथवा यदि सूत्रज्ञानं नास्ति तर्हि एतावत् अपि ज्ञातुं शक्यते। पश्यतु, गणविकरण प्रत्ययाः सन्ति। गणविकरण प्रत्ययाः के ते? वदतु। गणविकरण प्रत्ययाः
शप शन शन श शप शन श उ श्ना नम् निच सर्वे अस्ति किल सर्वे अस्ति किल भवतु गणविकरणप्रत्ययः विकरणप्रत्ययः अपि अस्ति अस्माभिः दृष्टं विकरणप्रत्ययः ते के विकरणप्रत्ययः यक् अस्ति गणविकरणप्रत्ययः उदाहरणार्थं शप शन श उ श उ श्ना न स्नु एते गणविकरणप्रत्ययाः 5 6 7 श्नम् अपि अस्ति 7 विकरणप्रत्ययः यक् अस्ति स्य अस्ति तास् इति स्य इति प्रत्ययः कुत्र प्रयुज्यते भविष्यत् भविष्यति स्यन् धातोः लिट् प्रत्यय तत्र भवति अत्र गणविकरणप्रत्ययाः विकरणप्रत्ययाः तद्वत् सनादि प्रत्ययाः सन् आदि आदिपदा तत्र 12 प्रत्ययाः सन्ति सन् काम्यच यङ् चेष् निच् इति एते प्रत्ययाः 12 प्रत्ययाः सन्ति विकरणप्रत्ययाः अपि सन्ति बहवः विकरणप्रत्ययाः सन्ति यथा विकरणप्रत्ययः स्यात् तास् इति प्रत्ययाः सन्ति अत्र पश्यतु ये प्रत्ययाः सन् प्रत्ययः अस्ति सन् यच् यश् इति 12 प्रत्ययाः सन्ति इत्यादि एतान् प्रत्ययान् वर्जयित्वा ये प्रत्ययाः धातोः परः भवति तेषां नाम कृत् इत्यपि ज्ञातुं शक्यते कृत् प्रत्ययाः पूर्वं मया उक्तं सूत्रदृष्ट्या उक्तं धातोः इति एकम् अधिकारसूत्रम् अस्ति तत्र धातुषु अधिकारेषु धातु अधिकारे ये प्रत्ययाः तिङ् भिन्नाः डिफरेंट फ्रॉम तिङ् इति कति प्रत्ययाः सन्ति 18 प्रत्ययाः सन्ति किल तिङ् प्रत्ययाः तिङ् भिन्नाः तिङः भिन्नाः डिफरेंट फ्रॉम तिङ् प्रत्ययास् अदर प्रत्ययास् all the other प्रत्ययास् सर्वे प्रत्ययाः कृत् प्रत्ययाः इति ज्ञातुं शक्यते एतत् सूत्रद्वारा अथवा गणविकरणप्रत्ययाः सन्ति विकरणप्रत्ययाः अपि सन्ति सनादि प्रत्ययाः अपि सन्ति एतान् प्रत्ययान् वर्जयित्वा ये प्रत्ययाः धातोः परः भवति ते कृत् प्रत्ययाः इति अपि ज्ञातुं शक्यते अत्र अस्माभिः सूत्रं न उक्तं सूत्रं विना एव ये प्रत्ययाः तिङ् भिन्नाः अपि क्षम्यतां तिङ् प्रत्ययः अपि अस्ति किल कति प्रत्ययाः सन्ति 18 प्रत्ययाः तिङ् तिप्तसि इति तिप्तसि सिप्तस्त बिप्तस्मस् इति एते प्रत्ययाः तत्र अस्ति किल क्षम्यताम् एकनिमिषम् तत्र तिङ् तिप्तसि इति इत्यादयः प्रत्ययाः एते एतान् प्रत्ययान् वर्जयित्वा ये प्रत्ययाः धातोः परः
ये प्रत्ययाः धातोः परः भवन्ति ते कृत् प्रत्ययाः इति ज्ञायन्ते। कृत् प्रत्ययाः के इति कृत् प्रत्ययः के इति द्विप्रकारेण मया उक्तम्। धातोः इति अधिकारे ये प्रत्ययाः तिङ् भिन्नाः ते कृत् प्रत्ययाः इति एकम् एक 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 इति इति सूत्रप्रकारेण अपि तिङ् प्रत्ययः इति वक्तुं शक्यते। अथवा यदि एतत् क्लिष्टं भवति तर्हि एतावत् ज्ञातुं शक्यते। कथं? गणविकरणप्रत्ययाः, विकरणप्रत्ययाः, सनादिप्रत्ययः तथा तिङ् प्रत्ययाः सन्ति। एतान् प्रत्ययान् वर्जयित्वा ये प्रत्ययाः शेषाः सन्ति ते कृत् प्रत्ययाः, ते एव धातोः परः भवन्ति। अवगम्यते वा? Yes. In either way it can be explained. If you find difficult to understand this is simple. अतः कृत् प्रत्ययाः इत्युक्ते के? कृत् इति कृत् प्रत्ययाः धातोः इति सूत्रपाठे 191 तृतीय अध्याये प्रथमपादे 190तम सूत्रं। धातोः इति अधिकारे ये प्रत्ययाः उच्यन्ते तिङ् भिन्नाः प्रत्ययाः। तिङ् भिन्नाः प्रत्ययाः उच्यन्ते ते कृत् प्रत्ययाः भवन्ति। अवगम्यते वा? कृत् प्रत्ययाः भवन्ति। अथवा यदि अवगमने एतत् क्लिष्टं भवति तर्हि अथवा एतावदपि वक्तुं शक्यते। अथवा गणविकरण प्रत्ययः इत्युक्ते शप् शन् टम् इत्यादयः। न तु इत्यादयः, एतदेव इष्टं। विकरण प्रत्ययान् इत्युक्ते यक् स्य तस् इत्यादयः। तद्वत् सनादि प्रत्ययान् सनादि इति 12 प्रत्ययाः सन्ति। तत्र सन् क्यश् इति 12 प्रत्ययाः तान् वर्जयित्वा तिङ् इत्युक्ते तिप्तसीति इत्यादयः 18 इति 18 प्रत्ययाः तिङ् प्रत्ययान् तिङ् प्रत्ययान् च वर्जयित्वा ये प्रत्ययाः अवशिष्यन्ते ये प्रत्ययाः अवशिष्यन्ते ये अवशिष्ट प्रत्ययाः सन्ति। एतावत् ये अवशिष्ट प्रत्ययाः धातोः परः भवन्ति ते कृत् प्रत्ययाः।
अवगम्यते वा? हम्म। कृत् प्रत्ययाः के इति पृच्छेत् तस्य उत्तरं धातोः अधिकारे ये तिङ् भिन्नाः प्रत्ययाः सन्ति ते कृत् प्रत्ययः अथवा विकरणप्रत्ययान् सनादिप्रत्ययान् तिक् प्रत्ययान् च वर्जयित्वा ये प्रत्ययाः अवशिष्टाः ते कृत् प्रत्ययाः। गुरुजी गणविकरणप्रत्ययान् निच् एव भवति। निच् न तु गणविकरणप्रत्ययः। निच् प्रत्ययेन नूतन धातुः निष्पद्यते। निच् इति प्रत्ययः सनादिप्रत्यये अंतर्भवति। ओके। स्तन् केच् केश क्यङ् निच् निङ् आय इति प्रत्ययाः सन्ति तत्र सनादि। निच् न तु गणविकरणप्रत्ययः। गणविकरणप्रत्ययः कदा भवति? सार्वधातुक प्रत्यये परे धातोः परः गणविकरणप्रत्ययः भवति। पश्यतु, चुर् इति धातुः अस्ति। निच् प्रत्ययः कदा भवति? तिप् प्रत्ययः भवति अनन्तरं निच् भवति वा? न भवति। सार्वधातुक प्रत्यये परे यः प्रत्ययः भवति सः एव गणविकरणम्। उदाहरणार्थं भू धातुः अस्ति, भू प्लस् तिप्, भू तिप् इति सार्वधातुक प्रत्ययः। सार्वधातुक प्रत्यये परे धातोः तत्र किं भवति? तत्र गणविकरणप्रत्ययः भवति। किन्तु निच् विषये एतावत् न। चुर् इति चुरादिगण धातोः परः चुरादिभ्यः निच् भवति, येन नूतन धातुः आतिदेशिक धातुः निष्पद्यते। चोरी इति रूपं भवति, चोरी इति। अनन्तरं चोरी इति धातोः उदाहरणार्थं लट्लकार रूपं चोरी प्लस् तिप्, तिप् प्रत्ययः सार्वधातुक प्रत्ययः परे धातोः परः शप् भवति। चोरी इति आतिदेशिक धातुः भुवादिगणे भवति इति गन्तव्यम्। ये धातवः केनचित् प्रत्ययेन निष्पद्यन्ते ते सर्वे भुवादिगणे वर्तन्ते इति ज्ञातव्यम्। अतः शप् इति गणविकरणः। अतः एव उक्तं भुवादिगणः इति कोऽपि गणः नास्ति, दशगणाः एव सन्ति। भुवादिगणाः इत्युक्ते ये धातवः अवशिष्यन्ते, धातोः विभजनं कृत्वा दशगणे ये धातवः अवशिष्यन्ते ते सर्वे भुवादिगण एव भवन्ति इति तदेव भुवादिगणः इति उच्यते। अतः आतिदेशिक धातवः अपि भुवादिगण धातवः इति ज्ञायन्ते। अतः चुर् इति धातुः औपदेशिक धातुः धातुपाठे अस्ति दशमगणे। निष्पत्तिं योजयित्वा नूतन धातुः निष्पद्यते। सः धातुः भुवादिगणे अंतर्भवति इति मत्वा तेन सार्वधातुक प्रत्यये परे धातोः परः शप् प्रत्ययः। शप् इति प्रथमगणस्य गणविकरणप्रत्ययः तद्भवति। अत्र चिन्तयतु, निच् इति प्रत्ययः कदा भवति? धातोः परः एव भवति। अत्र न तु सार्वधातुके प्रत्यये परे निच् न भवति, अतः न तु गणविकरणप्रत्ययः। सनादि प्रत्ययेषु निच् प्रत्ययः पाठ्यते, तत्र एव अस्ति। अतः निच् न तु गणविकरणप्रत्ययः। विकरणप्रत्ययः इत्युक्ते उदाहरणार्थं कर्मणि अथवा भावे सार्वधातुक प्रत्यये परे धातोः परः यक् भवति, अथवा ऋट् लकार विषये धातोः परः यदा ऋट् लकारः भवति तदा स्य इति विकरणप्रत्ययः। सर्वेभ्यः धातुभ्यः धातुः कस्मिंश्चित् गणे अपि भवतु, विकरणप्रत्ययः तु स्या एव।
प्रथमगणस्य धातुः भवतु अथवा द्वितीय तृतीय चतुर्थ कस्मिंश्चित् गणे अपि धातुः भवतु किन्तु प्रत्ययः स्या एव। अतः एव स्या इति प्रत्ययस्य विकरणप्रत्ययः न तु गणविकरणप्रत्ययः। गणविकरणः इत्युक्ते यस्मिन् गणे धातुः वर्तते तद् गणानुसारं गणविकरणप्रत्ययः भवति। धातोः परः सार्वधातुकप्रत्यये परे सः एव गणविकरणप्रत्ययः। किन्तु अत्र स्या इति प्रत्ययः एव सर्वेभ्यः धातुभ्यः एव भवति किल। अतः विकरणप्रत्ययः। निच् प्रत्ययः न तु गणविकरणप्रत्ययः न तु विकरणप्रत्ययः अपि। तत्तु सनादिप्रत्ययः तेन नूतनधातुः सिद्ध्यति। अतः सनादि निच् प्रत्ययः भवतु। कृत् प्रत्यय विषये मया न स्मर्यते। मया पूर्वम् उक्तं वा न वा इति। कृत् प्रत्ययः के इति तदर्थमेव अत्र कृत् प्रत्ययः के इति उक्तं। पूर्वम् उक्तं वा कृत् प्रत्ययः के इति? अस्माभिः कृत् प्रत्यय बहवः कृत् प्रत्ययाः अस्माभिः दृष्टः। यथा त प्रत्ययः, तवतु प्रत्ययः, तुमन् प्रत्ययः, त्वा प्रत्ययः, तृच् इत्यादयः प्रत्ययाः दृष्टाः एव। ते सर्वे के कृत् प्रत्ययः एव। अतः कृत् प्रत्ययः के इति ज्ञातव्यम्। भवतु उक्तं वा न स्मर्यते। यदि न उक्तम् इदानीम् उक्तं ज्ञातुं शक्यते। इदानीं एतदेव ये प्रत्ययः कृत् प्रत्ययः यस्मिन् अन्ते भवति तदेव कृदन्तम् इति। कृदन्तं प्रातिपदिकं भवति। तस्य विभजनम् एतत् दृष्टं। पूर्वकृदन्ताः उत्तरकृदन्ताः इति एकप्रकारं विभक्तुं शक्यते। द्वितीयप्रकारं तदपि उक्तं कृत् प्रत्ययः सार्वधातुककृत् आर्धधातुककृत् इति। तत्र सार्वधातुककृत् प्रत्ययः नवकृत् प्रत्ययाः सन्ति। शत्रुशानच् विषये विस्तारेण दृष्टमेव किल। कति कक्षायां दृष्टम्। कति कक्षा द्रष्टव्यम्। एकवर्षादधिकमपि चिन्तयामि दृष्टमिति। शत्रुशानविषये विस्तारेण बहूनां वाक्यानाम् अनुवादः। शत्रुशानच् तत्रापि कर्मणि शानच् ऋट् शानच् इति विस्तारेण दृष्टम्। शत्रुशानच् इति एकं प्राजेक्ट् कृतं। लघु प्राजेक्ट् शत्रुशानच् इति प्रसिद्धौ प्रत्ययौ एतौ। अतः एव विस्तारेण दृष्टम्। एते प्रत्ययाः न तु प्रसिद्धाः किन्तु भाषायां दृश्यते एव। शानन् प्रत्ययः कदा भवति? केभ्यः धातुभ्यः शानन् प्रत्ययः भवति? पूञ् यज् धातु पूङ् यजोः शानन् इति सूत्रमस्ति। तद् अस्मिन् पत्रे एव अस्ति। पूङ् धातुः तथा यज् धातोः तेन पवमानः यजमानः इति रूपं सिद्ध्यति किल। शानन् शानन् इति प्रत्ययस्य रूपम् आन एव। अनुबन्ध निवृत्तये अनुबन्ध अपनयनं कृत्वा आन एव अवशिष्यते। तेन आन पू धातोः पूङ् इति आत्मनेपदी धातुः यज् धातुः अस्ति। ताभ्यामेव भवति शानन् प्रत्ययः। तेन पवमान यजमान इति कृदन्तं सिद्ध्यति। चानशपि
चानशपि तत्र अनुबन्धपरिणं कृत्वा आन एव भवति, तत्रापि शकारः इत्वर्णः, अतः सार्वधातुककृत्। द्रष्टुं शक्यते एतेषु प्रत्ययेषु शकारः इत्वर्ण इत् रूपेण अस्ति किल, इत्वर्णः, अतः एव सार्वधातुककृत्। अत्र शानश् इति प्रत्ययः, अत्र एक विशेषसूत्रमस्ति, ताच्छील्य ताच्छील्य वयोवचन वयोवन् शक्त्यर्थे शक्त्यार्थे चानश् प्रत्ययः भवति। तत् दृष्टं। कश् इति तत्र बहूनि सूत्राणि तत्र सन्ति। कश् इति तद्विषये विस्तारेण दृष्टं। कश् अनुबन्धपरिणं कृत्वा अ एव भवति किल, अ इति प्रत्ययः तु अ एव। कश् इति प्रत्ययः, तेन जडमजेयः वृक्षमजेयः इति नासिकान्त इति बहूनि रूपाणि सिद्ध्यन्ति। अनन्तरं श प्रत्ययः, तद्विषये गतवर्गे चिन्तयामि दृष्टवन्तः। श इति अत्र एतत् स्मर्तव्यं, श इति न तु तुदादिगणविकरणप्रत्ययः। श इति अत्र सार्वधातुक कृत् प्रत्ययः। अत्र पश्यतु, श इति श प्रत्ययः, अत्र कीदृशः प्रत्ययः? श सार्वधातुक कृत् कृत् प्रत्ययः किल भवतु। अत्रापि श अस्ति, गणविकरणप्रत्ययः। कीदृशः प्रत्ययः एषः गणविकरणप्रत्ययः? वदतु। सार्वधातुक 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 प्रत्ययः एव। कृत्वा कृत् प्रत्ययः वा? न, वर्जयित्वा, तेषान् वर्जयित्वा एव। एतेन ज्ञातुं शक्यते एषः गणविकरणप्रत्ययः धातोः इति अस्मिन् अधिकारे न अस्ति। धातोः इति अधिकारे ये तिङ्भिन्नाः प्रत्ययाः ते कृत् प्रत्ययः इति उक्तं किल। श इति प्रत्ययः न तु कृत् प्रत्ययः, अतः कुत्र भवति? धातोः इति अधिकारे नास्ति। अवगन्तुं शक्यते किल? सिम्पल्। श इति दिस् इस् गणविकरण प्रत्यय. Ganavikara pratyas are excluded from Krita, from enjoying the status of Krita. Krit pratyas are under this adhikara. Therefore, Sha pratyaya must be where it is, we don't know. Let it be where it is not under this adhikara. That much we know. Right? It is before this adhikara. Dhatoho iti etat sutram, adhikara sutram. अधिकारसूत्रस्य व्याप्तिः तृतीय अध्यायस्य अन्तिमपादपर्यन्तम् अस्ति. This धातोः, this adhikara spans, its scope is up to the last section of the third chapter. That is dhatoh 3-4. Because up to 3-4 only the pratyas are added after the dhatu. 4-1 onwards starts from the pratyas are to pratipadikam. We don't have to consider at all. Okay, I'll write dhatoh iti etat adhikara sutrasya vyaptihi, its scope. Vyaptihi tritiya dhyayasya antima padasya. Kati padaha santi ekasmin अध्याये? चत्वारः पादाः. अन्तिम पादस्य अन्तिम सूत्रपर्यन्तम् अस्ति किल. So therefore
therefore what this sh pratyah gana vikarana pratyah kutra asti? It should be before 319. Before. That's what simple. That is what before. In fact, that is what krit pratyaha. Krit pratyaha is the thing. That is the sutra. Krit, I think. a thing. A thing is nothing. Thing binnaha ye pratyaha. Te Krit. ke. Te krit pratyaha. Thing binnaha pratyaha. 3191 dhatoho. Then 3192 is tatra, that is not required. 3193. So this is what I expect. The thing is this. Another way of explaining without sutram is this. Whichever you like, you take it. Yeah. Okay. Kash. Okay. Sha. Ataha sha iti pratyah na tu gana vikarana pratyah sarvadhatuka krit. Gana vikarana pratyah krit pratyah na bhavanti. Okay. This all these points you do remember. So sha iti vikarana pratyaya vishaye, sorry, krit pratyaya vishaye अस्माभिः एतद्दृष्टं पाघ्राद्मा दिङ् दृशः श प्रत्ययः भवति उपसर्गिक धातोः अनुपसर्गात् एतेभ्यः धातुभ्यः श प्रत्ययः भवति तेन प्रातिपदिकं किमपि प्रातिपदिकं सिद्ध्यति ददाति धा धातोः धा इति धातोः श प्रत्ययं योजयित्वा ददः ददः इति रूपम् धा धातोः ददः धा धातोः ददः इति रूपं सिद्ध्यति अनन्तरं भावार्थे श प्रत्ययः अस्ति तेन किं भवति भावार्थे श क्रिया इति रूपं क्रिया इति स्त्रीलिङ्गे क्रिया क्रियापदं क्रिया कर्म एक्शन अस्ति किल कृ धातोः श प्रत्ययं भावार्थे योजयित्वा तत्र यक् प्रत्ययः भवति तेन यथा यक् कर्मणि प्रयोगे अस्माभिः दृष्टं यक् प्रत्यये परे धातोः ऋकारस्य स्थाने रि आदेशः भवति तेन क्री भवति रि आदेशः तत्तु कर्मणि प्रयोगः अस्माभिः दृष्टं रि क्री प्लस यक् प्लस अ क्रिया स्त्रीलिङ्गे टाप् प्रत्ययं योजयित्वा टाप् इति स्त्रीलिङ्गे यथा अजः अस्ति अज अस्ति पुल्लिङ्गे स्त्रीलिङ्गरूपम् अज तद्वत् स्त्रीलिङ्गे क्रिया क्रिया इति रूपम् अत्र अन्यः विषयः अपि अस्ति तदपि अत्र ज्ञातव्यं मया न अत्र उक्तं पश्यतु भावार्थे श प्रत्ययः इति उक्तं मया भावार्थे श यदि भावार्थे श प्रत्ययः भावार्थे यदि भावार्थे श प्रत्ययः न भवति चेत् तर्हि किं भवति भावार्थे श प्रत्ययः श प्रत्ययं योजयित्वा धातोः उदाहरणार्थं कृ धातोः क्रिया इति रूपं भावार्थे श प्रत्ययः न भवति चेत् तत्र किं भवति कृ धातोः श प्रत्ययं योजयित्वा वदतु कृ धातोः न तु भावार्थे कृ प्लस श भावार्थे इत्युक्ते किं धातोः अर्थे एव भावार्थे भावे प्रयोगः इति वयं जानीमः किल पठ्यते इत्युक्ते किं पठ्यते इत्युक्ते केवलं पठन क्रिया एव उक्तम् अस्ति रीडिंग कः पठति अथवा किं पठति इति अत्र न उक्तं पठ्यते एव रीडिंग एक्शन इज हैपनिंग रीडिंग वाज इज रेड बीइंग रेड किमपि भवतु तदेव भावार्थे यदि भावार्थे न प्रयुज्यते
उदाहरणार्थं कृ धातुः एव स्वीकृत्वा तत्र न तु भावार्थे तत्र किं भवति भावे कृ प्लस शक् भावे यक् प्रत्यय भवति भावार्थे यक् न भवति तत् भावार्थे न भवति तत्र किं भवति कृ प्लस श अत्र शकारस्य शकारः इत्वर्णः तस्य तस्य लोपः भवति लोपं कृत्वा अ कृ प्लस अ गणविकरण प्रत्ययः भवति सार्वधातुक कृत् कथं कर् भवति अङ्गकार्यं कथं भवति सार्वधातुक अपित् ङित्वत् भवति अतः अङ्गकार्यं न भवति एव किल यस् आर् नो सार्वधातुक अपित् ङित्वत् भवति तेन अङ्गकार्यं निषिध्यते अतः कृ कथं कर् भवति गणविकरण प्रत्ययः भवति गणविकरण प्रत्ययः बिकास् आफ् सार्वधातुक गणविकरणशुक्लं कृ धातोः क्षम्यताम् अत्र but kru dhatu is not in the list for sha pratyaya na guruji एकनिमिषं या इट्स् नाट् इन् द लिस्ट् कृ धातु नो भावार्थे उत्तरकृदन्त भावार्थे श प्रत्ययः भवति चिन्तनीयम् अत्र नास्ति किन्तु भावार्थे अपि श प्रत्ययः अस्ति कृत् प्रत्ययः तद्भवति भावार्थे श प्रत्ययः धातोः तत्तु स्त्रीयाम् इति अधिकारे वर्तते तेन क्रिया इति रूपं सिद्ध्यति तेन क्रिया इति रूपं भावार्थे श प्रत्ययः तत्तु स्त्रीलिङ्गे स्त्रियां तिन् इति अधिकारे वर्तते तत्र स्त्रियां तिन् इति अधिकारे श प्रत्ययः वर्तते श प्रत्ययः अस्ति तत्तु भावार्थे प्रयुज्यते श्रियाम् इति अतः एव ता प्रत्ययः योजयित्वा क्रिया इति रूपम् इति 394 क्रियाम् अधिकारे श प्रत्ययः वर्तते भावार्थे प्रयुज्यते तदपि तेन कृ धातोः रूपं क्रिया इति यदि भवतु तत्र न तु डुक्रिङ् तनादि तत्र अन्यविषयमपि यथा एतद् धातुं स्वीकुर्मः पश्यतु क्रीङ् इति धातु तत्तु डुक्रिङ् क्रीङ् इति द्रव्यविनिमये इति धातुः कस्मिन् गणे रेयादिगणे 9th काञ्जुगेशन् नवमगणे अस्ति किल क्रीङ् इति धातुः अस्ति क्री धातु द्रव्यविनिमये 3 प्लस् अत्र पश्यतु 3 प्लस् 3 प्लस् 3 प्लस् अ अत्र किं भवति सार्वधातुक प्रत्ययः अस्ति किन्तु अपित्वात् अङ्गकार्यं न भवति इकारस्य स्थाने एकारः आदेशः न भवति किन्तु अङ्गकार्यं न भवति किन्तु अन्यत् अङ्गकार्यं भवति किं तत् अस्माभिः पूर्वं दृष्टं धातुः इकारान्त धातुः प्रत्ययः अजादि प्रत्ययः विवर्णान्त उवर्णान्त धातोः परः अजादि प्रत्ययः भवति चेत् तर्हि किं भवति
तर्हि किं भवति? शत्रु चिन्तयामि, शत्रु विषये अस्माभिः दृष्टम् एतत्। पश्यतु, यथा शक् धातुः अस्ति, शक् इति शक् धातोः, शक् इति धातुः स्वादिगणे वर्तते, पञ्चमगणे। शक् धातोः प्रथमपुरुष बहुवचनरूपं किं? शक् प्लस् अन्ति कथं शक्नुवन्ति भवति? शक् प्लस् नु, गणविकरणः श्नु किल? शक् प्लस् श्नु, श्नु नु, शक्नु प्लस् अन्ति, शक्नु प्लस् अन्ति किं भवति? उ प्लस् उ आदेश comes, तदेव अत्रापि उ आदेश। अत्र इवर्णान्त उवर्णान्त धातोः तथा श्नु प्रत्ययानां च परः अजादि प्रत्ययः भवति चेत् तर्हि किं भवति? उकारस्य स्थाने उवङ्, इवर्णान्त उवर्णान्त धातोः स्थाने इयङ् आदेशः भवति। तदेव सम्पूर्णसूत्रम्। सम्पूर्णसूत्रम् अस्माभिः न दृष्टम्। तत्र उक्तम् अचि अजादि प्रत्यये परे श्नु, अचिष्णु धातु ब्रुवाम्, अचिष्णु धातु ब्रुवाम् इयङ् उवङ् इति तदेव सूत्रम्। अचिष्णु धातु ब्रुवाम् युवोः इत्युक्ते श्नु इति गणविकरण प्रत्ययः अस्ति, तद्विषये अस्माभिः दृष्टम्। अजादि प्रत्यये परे तर्हि श्नु, श्नु इति अस्ति नकार प्लस् उ, तत्र पञ्चमगणे अस्माभिः दृष्टम्। उकारात् पूर्वं यदि संयोगवर्णः अस्ति तत्र उकारस्य स्थाने उ आदेशः भवति, तेनैव शक्नुवन्ति इति रूपम्। स्मर्यते किं? तत्र दृष्टं शक्नुवन्ति इति रूपम्। अतः एव शक्नुवन्ति। अथवा किं भवति? उकारस्य स्थाने वकारः आदेशः क्रियते चेत् शक्नुवन्ति, तत् अनिष्टरूपं भवति। तत्र रूपं शक्नुवन्ति, एतत् रूपं शुद्धरूपं वा न? अतः उकारस्य स्थाने उ आदेशः भवति इति दृष्टं पूर्वं। तेन किं भवति? अकार प्लस् उ नु, अकार प्लस् अ व शक्नुवन्ति इति रूपम्। तत्र श्नु विषये अस्माभिः दृष्टम्। अत्र इवर्णान्त उवर्णान्त, अत्र श्नु अस्ति, धातुः अस्ति, ब्रू इति प्रातिपदिकम् अपि अस्ति, तद्विषये चिन्ता मास्तु। इदानीं धातुः केवलं धातुः एव, धातुः यवोः इत्युक्ते इवर्णान्त उवर्णान्त धातोः, इवर्णान्त उवर्णान्त धातोः इकारस्य स्थाने इयङ् आदेशः भवति, तथा उकारान्त धातोः अजादि प्रत्यये परे उवङ् आदेशः भवति। तेन अत्र क्री इति धातुः अजादि प्रत्ययः अस्ति, तेन क्री इति विवर्णान्तस्थाने इयङ् क्रिय इति आदेशः भवति। तेन रूपं किं? क्रिय, तेन रूपं क्रिया भवति। स्त्रीलिङ्गे स्त्रीलिङ्गे किं भवति? टाप् प्रत्ययं योजयित्वा क्रियापद क्रिया इति रूपं सिद्ध्यति। अस्य अर्थः भिन्नः। भावार्थे कृधातोः श प्रत्ययं योजयित्वा अनन्तरं स्त्रीलिङ्गे क्रिया, न तु भावार्थे द्रव्य विनिमये, न तु भावार्थे। अत्र यदि भावार्थे श प्रत्ययः न भवति, क्री धातुः अन्य धातुः, न तु कृ धातुः, तत्र किं रूपं? क्रिया इति रूपं, किन्तु अर्थः भिन्नः। क्रिया इत्युक्ते किं? क्रिया इति इत्युक्ते
बयिंग यदि श प्रत्यय भावार्थे न भवति तत्र अत्र न तु धात्वर्थे प्रयुज्यते क्रिया इति युक्ते बयिंग तो बयिंग व्हाट इज द मीनिंग buyer, बयर् भावार्थे कर्तर्यर्थे बयर् वक्तुं शक्यते बयर् बट चिन्तनीयं I need to check. But Guruji, creeing is also not there in the list for Cree to yeah. Creeing dhatu is also not there in the list, no Guruji, for Kartari Sha. स्त्रियाम् अधिकारे श इति प्रत्ययः अस्ति तद्रूपमेव उक्तमस्ति अत्र श प्रत्यय is not covered in the three sutra. That's okay. But where else sh pratyaya is there in the sutra? That is given. Okay. It is not only contained by the three. There sh pratyaya is mentioned in the first sutra and coming as anuvritti for the other sutra. That is one place. It is not that sh pratyaya is located only in one place. Atra eva asti anyatra nasti iti kopi niyamah asti va? No. Atra asti 137 tatra sh अनुवृत्ति रूपेण 139 सूत्र पर्यन्तं श प्रत्ययः भवति एतेभ्यः धातुभ्यः कर्तर्यर्थे अन्य स्थले अपि श प्रत्ययः अस्ति तदेव कर्तर्यर्थे स्त्रियां तिन् स्त्रीलिङ्गे तिन् प्रत्ययः भवति स्त्रीलिङ्ग अधिकारे तत्र स्त्रियां तिन् इति अधिकारे अपि श प्रत्ययः दृश्यते भावार्थे श कुत्र अस्ति इति किं सूत्रम् इति द्रष्टव्यं लिखिष्यामि तत्र यदि भावार्थे न प्रयुज्यते अन्य धातु क्रीन् धातुः अपि रूपं क्रिया इति समानरूपं भवति किन्तु अर्थतः भेदः अस्ति किल ओके इच्छा इति एकं सूत्रमपि अस्ति स्त्रियां तिन् इति अधिकारे भावार्थे इष्धातोः श प्रत्ययः भवति तेन इच्छा इति रूपं निपात्यते निपातनम् इत्युक्ते कथं भवति इति न उक्तम् अस्ति किन्तु इच्छा इति रूपं भवति इति ज्ञातव्यम् इच्छा कथं ज्ञातुं शक्यते इच्छा इति पाणिनिमहर्षिणा एव उक्तम् अस्ति इच्छा इति सूत्रम् अस्ति इष्धातोः श प्रत्ययं योजयित्वा इच्छा इति रूपम् यदि भावार्थे प्रयुज्यते तर्हि किं भवति इष् प्लस् श तत्र विकरणप्रत्ययः भवति यक् भवति तेन इष्य इति रूपं तत्तु भावार्थे यदा भावार्थे प्रयुज्यते तत्र यत् भवति तत्र यक् इति प्रत्ययः भवति भावार्थे भावकर्मणोः इन भावे प्रयोगः इन कर्मणि प्रयोगः सार्वधातुक प्रत्यये परे यक् भवति अंडरस्टैंड इन कर्मणि प्रयोगः इन भावे प्रयोगः when a sarvadhatuka pratyaya follows a dhatu yak pratyaya will come kartari when a sarvadhatuka pratyaya pare dhatoho paraha gana vikarana pratyaya bhavati कर्मणि अथवा भावे प्रयोगे अथवा भावे प्रयोगे सार्वधातुक प्रत्यय परे when a सार्वधातुक प्रत्यय follows धातोः परः यक् विकरण प्रत्ययः भवति राइट यदि धातुः अत्र यदि प्रत्ययः अत्र भावार्थे प्रयुज्यते तत्र यक् गण विकरण प्रत्ययः भवति तेन इष्य इति रूपम् तदेव अत्रापि उक्तं यदि भावार्थे प्रयुज्यते कृ धातु श प्रत्ययं योजयित्वा यक् भवति तेन क्रिया इति रूपं भावार्थे
किन्तु अत्र भावार्थे न प्रयुज्यते। अत्र यद्यपि सार्वधातुकप्रत्ययः अस्ति तथापि यक् प्रत्ययः न भवति। किमर्थं न भवति? भावार्थे न भवति धातोः परः। रैट्, अंडर्स्टैंड? Therefore, Yes. क्रिया इति रूपं क्री धातोः, क्रिया इति रूपमपि समानरूपं यथा कृ धातोः क्रिया इति रूपं भावार्थे भवति तद्वत् क्रिया इति क्री धातोः रूपमपि समानरूपम् अस्ति, किन्तु अर्थतः भेदः अस्ति। गुरुजी, जस्ट नोट। अत्र गणविकरणप्रत्ययः न भवति गुरुजी। कुत्र? क्रिया क्री धातु परे न भवति। कथं भवति? भावार्थे न अत्र प्रयुज्यते शप्रत्ययः। भावे कर्मणि सार्वधातुक प्रत्यय परे एव धातोः परः विकरण प्रत्ययः भवति। अत्र भावार्थे प्रयुज्यते वा? भावार्थे शप्रत्ययः न भवति चेत्, रैट्? विकरणप्रत्ययः न गुरुजी, गणविकरणप्रत्ययः। घनविकरणप्रत्ययः घनविकरणप्रत्ययः कदा भवति? कदा भवति? कर्तरि सार्वधातुके। ओ, ओके। कर्तरि सार्वधातुके घनविकरणप्रत्ययः। भावकर्मणोः यत् प्रत्ययः न तु भावार्थे, न तु कर्तरि अर्थे अपि। कर्तरि अर्थे तर्हि किं भवति? देन् you cannot do it. Okay, like that it's not there. Kri kartari prayujate means kartari means not karta. Then kartari sarvadhatake pratyaya pare then shna gana vikara krinati iti rupam bhavati. Krinati, krinitaha, krinanti iti tinganta rupam. Understand? Okay. Is it clear? Okay. Yes. Not too much into it. Just understand what is told. They were limited. This is enough. Then I will complete in another 5 minutes quickly. Today we have to complete because otherwise this will be hanging. Ekam martikam asti paricharya mrigaya atatya tat yanam upasankyanam iti इति वार्तिकम् अस्ति। एकं वार्तिकं तेन किं भवति? एतेन वार्तिकेन परिचर्या मृगया अठाट्य एते शब्दाः निपात्यन्ते। कथं? परि इति निपातनम्। एते निपात्यन्ते परि उपसर्गात् सृ धातोः शप् प्रत्ययः तेन परिसर्या इति रूपम्। अनन्तरं टाप् प्रत्ययः तेन टाप् परिसर्या। तद्वत् Nipatanam is ready-made. You cannot say, there is no rule how this is derived. This is parisr. This is parichar. Pari plus char plus sha plus tap. Tadvata atrapi pari plus not pari kamita mriga plus mrug plus sha. Mriga iti dhatu asti dashamagane mrug plus sha plus tap mrigaya atra at plus sha. We cannot derive how atatya comes. It's all nipatyante. Tatya. At dhatu, dhatu sha pratyaya.
then एतत् विचित्रं रूपं. You see here, धातोः अटिति धातुः यकारः दृश्यते इत्युक्ते यक् प्रत्ययः भवति. कथं भवति इति निपात्यन्ते, निपातनं यकारः भवति. अट् धातोः द्वित्वमपि अत्र दृश्यते, द्वित्वमपि. So many things happen. That is atatya. The Vartika says these also nipatanam should be mentioned. Panini Maharshi has not mentioned. Sutre Panini Maharshi nana uttam ataha Vartika karena uttam paricharya parisarya ete shabdaha bhashayam santi ataha te shabdaha Vartika karena uttaha ete api एते अपि धातुभ्यः श प्रत्ययं योजयित्वा सिद्ध्यति इति. परिसर्या इत्युक्ते तत्र उक्तमस्ति पेराम्बुलेशन्. परिचर्या मीन्स् अटेण्डिङ्ग्, परिचारक, अटेण्डेन्स्, I mean nurse, attender. Mrigaya is hunting, mrigayati. Atatya is, dhatu is to roam around. Ata, moving around. Atatya means the one moves around. One who, not the one who has the habit of moving around. Habit, not one. It's about talks about the habit. These are all irregularly formed words. That is nipatana, ready-made words. The meaning, okay. Chad means to move around. So therefore, chad means to move. But the pari upasargena tena service attendant paricharakaha ityarte prayujyate. Sru dhatu, sru also gatyartaka dhatu, move around. Ataha perambulation. Mriga, to search, hunt, hunting. This is move around, moving around, having the habit of moving around, roaming around. Iti arte एतेभ्यः धातुभ्यः श प्रत्ययः भवति. एकम् अन्यं वार्तिकमपि अस्ति. जागर्तेः, जागर्ते अकारो वा इति अन्यवार्तिकमपि अस्ति. जागृधातोः, अत्र जागृधातोः श प्रत्ययं योजयित्वा, जागृ इति अनेकाच् धातुः, जागृधातोः योजयित्वा, then रूपम् is जागर्या. Just to note, this is enough. जागर्या इति रूपम्. जागर्तेः akaro va. Akara also can come. Sha pratyaya also can come. So therefore we get jagarya. Jagarya means waking, jagrudhatu. Okay. So therefore jagarya, we are interested only sha pratyaya. Therefore jagarya. Apratyaya also will come. That is what sutra says. Jagartehe akaraha api bhavati. Apratyaya api bhavati. Kintu अस्माकं कृते श प्रत्ययः एव. जागर्या इति रूपम् इत्युक्ते वेकिंग इति अर्थः. Okay. So then we have covered all the sarvadhartuka this pratyayas. Then another two pratyayas are there. Just quickly. Yesh iti pratyayah. So yesh pratyayah. So it's a sutram. Avachakshecha. The sutre drashtam shakyate 115 34115. चक्षिंदातोः अवपूर्वक चक्षधातोः येष प्रत्ययः भवति. चक्षिंग, चक्ष means to say, चक्षिंग. So that dhatu with ava upasarga, ava upasargika चक्षिंदातोः येष प्रत्ययः भवति.
So tena rupam ava plus chaksh plus ava chaksh plus a is a only. Ava chakshe iti rupam. So ava chakshe is the used in the Veda. The Vedeshu ava chakshe. You can see this in the Veda. So therefore it is not important for us. Just to note, it's all given. That is, you can see the usage of yesh pratyaya. Krityarte chandasi. So yesh pratyaya kritya. Kritya means we know. Kritya is already we have seen. What is kritya? Krityarte chandasi eshaha pratyaya dishyate. What is krityarte? Kartari. Krityarte is denoting karma, not kartari. Oh, Kritya. ऐष अतिसर्ग प्राप्त कालेषु अथवा आवश्यकार्थे योग्यार्थे अर्हार्थे शक्यार्थे कृत्याः that yat nyat kyap that is kritya. In chandasi it is used. Chandasi krityarthe avapurvaka chakshindatoho this pratyaya will come. Okay. You can see. Fine. Okay, then that's what he says, avachakshe. So krityate chandasi avapurvaka chakshindatoho yesh pratyaya nipatyate. Then last one, which is shadyai. You have this shadyai, then shadyain. This is also comes in the Veda. So all these, there is one long sutra which is not required. Just I'm writing. Pa plus, for example, pa plus shadyai. Pa plus shadyai. Shad is padatu plus shad. Now shadya is sarvadhatuka pratyaya. It is in the Veda. It is used. It's a sarvadhatuka. There, what happens? Pa plus shab plus. Just to note. Okay. Adyai. So by that you get the form. Pa will become pib. Then piba plus a is piba. Then we get pibadyai. Pibadyai iti form. This also you see in the Veda. Pibadyai. There is a long sutra. I will maybe copy the notes later. So chandasi, this pratyaya is seen. This pratyaya is seen. The tuman pratyaya is tuman pratyayantam. Tuman pratyayanta is avyaya. Patitum, gantum, right? Similarly, this shadgi pratyaya also, pratyayanta shabda is avyayam. In fact, avyayam sanya tva tosun kasunaha trinme janta. One sutram is that. This is ejanta rupam. Ejanta krit pratyaya, right? I. So ejanta kritantas are avyayam. So this is avyayam pibadyai. So shadyai or shadyain, two pratyayas are seen. Yes, in the Veda, adding that to the dhatu, we get avyayam. Yes. I think with this, kritan sarvadhatuka kritantaha samaptaha, this much. Avyayam is a big topic. Okay. What avyayam we know is only few. Swaradi nipatam avyayam taditacha sarvadhatiki kridmejantaha kvatosun kasunaha. There are many sutras which define avyayams. One sutra says, krid me jantaha, krid me jantaha, that is makaranta krit pratyaya, ejanta krit pratyasat avyayam. The makaranta krit pratyaya, for that example, tuman pratyaya, pratyanta shabdanam,
तुम शब्दांत प्रत्यय सुमन प्रत्ययान्त शब्दाः अव्यय शब्दाः तद्वत् एजन्ताः अव्ययम् अव्ययाः इति अव्ययानि right. So these are all ejanta shabda shadyai shadyain. So avyaya indeclinable seen in the Veda. That much is enough. सार्वधातुक कृदंताः समाप्ताः. आगामी कक्षायाम् आदधातुक कृदंत विषये विस्तारेण पठनं कुर्मः. आदधातुक कृदंताः is huge. It will take time. We will see slowly. We'll stop here. Om Purnamadah Purnamidham Purnat Purnamudachyate पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ओम शांति शांति शांतिः. हरिः ओम श्री गुरुभ्यो नमः. हरिः ओम. धन्यवादः. Don't worry if you don't understand certain things. It is not complete. You cannot say everything. It's not possible also. Just note. All these words, such things are there. That much you note is enough. Okay. Yes. Okay. Just for the sake of completion, I covered all the sutra. That's it. I mean, not sutra, just covered the pratyas. Okay. Yes. Yes, If Guruji. you have any doubts, you can ask. Guruji, ejanta pratyayas are avyaya, right? Yes. There is one sutra, because you're asking, telling. Krin me jantaha. You split this. Sandhi. Use Sandhi Vicheda. Krit, ejanta. Yes. It is Krita plus Ejanta. And Makara is there in between. That is Krita Makara. But Sandhi the Takara Parasavarna. Right? Yanaha Anunasike Anunasiko Krita. The Krita. So Antaha is the age. Split like this. So Antaha Makara Antaha Krit Pratyaha. Age Antaha Krit Pratyaha. Antaha Krit Pratyantaha. Makaranta Krit Pratyanta Shabdaha. Age Anta Age Krit Pratyanta. Age iti Krit Pratyaha. Age Krit Pratyanta Shabdaha Avyayani. Are avyayas, indeclinable. So here we have Shadyai. Then here also Nakara is it. Shadyai. Ejanta. That's why I gave the known example. Tumun. Tumun is tum. Krit. Makaranta krit. Shadyai Shadyain are Ejanta krit. Tena avyayam siddhyati. Indeclinable. Which are seen in the Veda. Don't see, do not see in the local language. Bhashayam na drishyate. Vedeshu eva. Right? Yes. Just note. Avyaya is not just one definition. There are many, there are 3 or 5, 4 sutras are there. They define what avyayam is. Okay. Understand? Yes, Okay. Guruji. Thank you. Dhanyavadaha. Dhanyavadaha, Guruji. Dhanyavadaha, Guruji. Dhanyavadaha.